तामर शिरस्तटे रत्न दीप्ति तोया विभासि चरणा भुजयुग्ममीशं अर्हन्ते मुन्नते पदे पदे माभिनमे तन्मूर्ति शोधभिषेक विधिं करेसि। अत पौर्वाणिक देववंदनायां पूर्वाचार्य सकलक्षार्थं भाव पूजा बंधनस्तव समेतं श्री पंच महागुरु भक्ति सर्गं कुर्वेम। इमास्दितरा प्रतिमा जिनसे संस्नापयन्ति पुरहूत मुखादयष्टा सद्भावलब्धि समय आदि निमित्त योगा तत्वे विमोज्ज्वल दिया कुसुमं क्षिपामि दिव्य पुष्पांजलि क्षिपामि। श्रीकार बनाए प्रमोद जी, श्री बनाए सुंदर सा, हाँ थाली घूम जाएगी। श्रीपीठ क्लप्ते विशदाक्षितोदयी श्रीप्रस्तरे पूर्ण शशांक कल्पै श्रीवर्तके चंद्रमसीति वार्तां सत्यापयन्ते श्रेयां लिखामि। ओम ह्रीमरम श्रीकार लेखनम करोमि। पांडुकशला पर हाथ लगाएं। कनकाद्रीनिवं कम्रं पावनं पुण्यकारणं स्थापयामि परम पीठं जनस्मराय भक्तिता। ओम ह्रीं श्री पीठ स्थापनं करोमि। हरिचामर सुदर्पण पीठ कुंभ तालध्वजा तप निवारक भूषिताग्रे वर्धस्य नंद जय पाठ पदाभिलिभि सिंहासने जिन भवन्ते महं श्रयामि। वृष्वादिषु वीरान्तान् जन्मप्तौ जिनचर्चितान् स्थापयामि अभिषेकाय भक्त्या पीठे महोत्सव। ओम ह्रीं श्री धरनाथ भगवान पांडुकशिला पीठे सिंहासने तिष्ठ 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 नमोस्तु करेंगे। हे भगवान नमोस्तु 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 भगवान। अपनी जगह में खड़े हो जाएं, जो जहां खड़ा हुआ था। कृष्ण परिवर्य विधौ सुरेंद्र क्षीराब्धिवारिभिरपुरयदुग्धकुम्भं तास्यां दृशानि विभावयथार्णीयान् संस्थापयि कुसुमचन्दनभूषिताग्रान् शातकुम्भ्य कौम्बोदान् क्षीराब्धिस्तु पूरितान् स्थापयामि जिनस्नाने चन्दनादि सुचर्चितान्। ओम ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। अर्घ लो आपस में, अर्घ लो एक दूसरे को दे दो अर्घ। आनंद निर्भर सुर परमादिगानै वादित्रपुर जय शब्दकला प्रशस्तै उद्गीयमान जगति पति कीर्ति में नाम पीठस्थलीं वसुविधार चरयोल्लसामि। ओम ह्रीं पीड़िताय जनाय अर्घम निर्पामति स्वाहा। श्रीमान प्रबंध निगड़ैरपि हीन तप्त गत्वापि भक्ति वशदा परमादिदेव त्वं कल्मष गणोन्मतनाय देव शुद्धोदके रविनयामि महाभिषेकम्। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं हं सं सं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरिते भगवते श्रीमते पवित्र तर्जनचित् स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्ताञ्जनान् सर्वार्थ सिद्धितान्। आप कलश करो, आप कलश करो। ओम ह्रीं श्री विश्वादि वीरांतान जलन स्नापमिति स्वाहा। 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 सकल भुवननाथम तब जिनेन्द्रम सुरेन्द्रै रविष्माप्तम स्नातकम स्नाप्य यत विश्वारामिण प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ओम ह्रीं श्री विश्वादि वीरांतान जलन स्नापमिति स्वाहा। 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 आने वाली 13 जुलाई दिन शनिवार देवादिदेव 1008 श्री नेमिनाथ भगवान का मोक्ष कल्याणक है। हम सब जो गिरनार नहीं जा पा रहे हैं, क्यों ना हम दुनिया के सर्वाधिक एनर्जी वाले भूगर्भ प्रकटित मुनिश्वतनाथ भगवान के समोसरण में विराजमान भूगर्भ से प्रकटित श्री नेमिनाथ भगवान का महाअभिषेक और महाशांति धारा करें। चिन्ह सहित प्रकटित श्री मुनिश्वतनाथ भगवान और भूगर्भ से प्रकटित श्री नेमिनाथ भगवान का प्रथम कलश 108 रिद्धि मंत्रों के माध्यम से 108 कलश महाशांति धारा, साथ ही साथ निर्वाण लाडू चढ़ाने का सौभाग्य जो भी परिवार लेना चाहता हो 13 जुलाई दिन शनिवार आपका हार्दिक स्वागत करता है। ज्ञानोदय परिवार नारेली अजमेर आएँ और अपने पुण्य का वर्धन करें, पापों का प्रक्षालन करें और जीवन को मंगलकारी बनाएं। निश्चित ही ये सौभाग्यशाली क्षण होगा कि देवादिदेव नेमिनाथ भगवान का हम मोक्ष कल्याणक महामहोत्सव के रूप में मनाएं और अपने पुण्य का वर्धन करें। चलिए 108 जय। ओम ह्रीं रम सुंदर शरीर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम सुगंधित बप्पू विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम श्वेत रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम मलमूत्र रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम हितमित वचन सहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम अतुलवल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम श्वेत रक्त विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम अष्टाधिक सहस्र लक्षण विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम समचतुर्थ संस्थान विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम वज्र विषम नारद सहनन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम सुभिक्षता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम आकाश गमन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम चतुर्मुख विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम दया दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम उपसर्ग रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम कबलाहार रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम संपूर्ण कला विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम नक्केश वृद्धि रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम अपलक दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम छाया रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम सर्व भाषा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम मैत्री भाव विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम दिशा निर्मलता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम निर्मल आकाश विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम सर्व ऋतु फलित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम निर्मल आकाश विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम निर्मल भूमि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम स्वर्ण कमल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम सुगंधित पवन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम जय ध्वनि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं रम गंधोदक उदक वृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम कंटक भूरहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम पंच आश्चर्य विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम धर्म चक्र विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम अष्टमंगल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम अशोक वृक्ष विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम सिंहासन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम चतुष्षष्टि चामर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम छत्रत्रय विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम भामंडल विशेषण श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम पुष्प वृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दुंदभि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दिव्य ध्वनि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अनंत ज्ञान विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अनंत दर्शन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अनंत सुख विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अनंत बल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अवधि ज्ञान बुद्धि रिद्धि श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम मने परे ज्ञान बुद्धि रिद्धि श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम केवल ज्ञान बुद्धि रिद्धि श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम बीज बुद्धि रिद्धि श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम कोष्ठ बुद्धि रिद्धि श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम पदानुसारणी बुद्धि रिद्धि श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम सभिन्न श्रोतत्व बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दूर स्वादित्व बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दूर स्पर्शत्व बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दूर घ्राणत्व बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दूर दर्शित्व बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दूर श्रवणत्व बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दशपूर्वित्व बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम चतुर्दश पूर्वित्व बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम अष्टांग महानिमित्त बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम प्रज्ञाश्रमण बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम प्रत्येक बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम बादित्य बुद्धिरिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अणिमा विक्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं महिमा विक्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम लघिमा विक्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं गरिमा विक्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम प्राप्ति विक्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम पराक्रम विक्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम ईशत विक्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम भाषित्य विक्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम अप्रतिघात विक्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अंतर्ध्यान विक्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम कामरूप विक्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम नवस्थलगामी चारणिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम जलचारणिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम जंघाचारणिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम फल पुष्पत्र चारणिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम अग्निधूम चारणिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम मेघधारा चारणिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम तंतु चारणिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम ज्योतिष चारणिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम मरुच्चारण क्रियारिद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम उग्र तप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम दीप्त तप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम तप्त तप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम महातप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम घोर तप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। ओम ह्रीं अरम घोर पराक्रम तप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं अघोर ब्रह्मचरित प्रद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम मन वचन काय त्रियुग बलद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम अमर्ष अशुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम छैलौषुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम जल्लाौषुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम मल्लाौषुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम विप्रुष औषुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम सर्वौषुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम मुख निर्विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम दृष्टि निर्विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम आसि विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम दृष्टि विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम क्षीर स्राविरसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम मधुस्राविरसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम अमृत स्राविरसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम सर्पी स्राविरसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम अक्षीण महानसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम अक्षीण महालय ऋद्धियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वाहा। श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं बं बं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते। ओम ह्रीं क्रों मं पापं खंडय खंडय जय जय दय दय पच पच पाचय पाचय। ओम नमो रं झं झीं छीं हं शा झं वं ह्रा या शा छां छीं छूं छे छै छौं छों छों छं छा छीं ह्रां ह्रीं ह्रूं ह्रे ह्रौ ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते ठाठास्माकं परम पूज्य आचार्य भगवंत श्री समय सागर जी महाराज, परम पूज्य निरापक श्रमण श्री योग सागर जी निरापक श्रमण श्री नियम सागर जी ज्ञानोदय तीर्थंकर निरापक श्रमण श्री सुधा सागर जी महाराज, प्रमाण सागर जी, वीर सागर जी आदि समस्त राजस्य श्री रस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा एवस्माकं कार्य सिद्धार्थं सर्वमार्थं श्रीमद्भगवत् अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान प्रमोद कुमार जी, श्रीमती राजेश जी जैन, अभिषेक जैन, श्रीमती अभिलाषा जैन, नागपुर निवासना पूरे परिवार के लिए मंगलमय शुभकामना। श्रावक श्रेष्ठ श्रीमान श्री रजनी जैन स्वास्थ्य लाभ के लिए मंगलमय शुभकामना। बीपी डाउन रेन मंगलकामना। रजनी जी के लिए मंगलमय शुभकामना। दीपक जी जॉब में सफलता के लिए मंगलमय शुभकामना। वरुण जी, अनंत जी नोएडा निवास समस्त परिवार। अक्षत जी पांडे स्वास्थ्य लाभार्थम कैंसर रोग निवारणार्थम अक्षत पांडे के लिए बहुत बहुत मंगलमय शुभकामना। कानपुर निवासना शीघ्र कैंसर रोग निवारणार्थम रामलाल जी, कलावती जी, राजेश जी, ईसा जी, आशीष जी, रचना जी, दिशान जी, पार्थ जी, सुसनेर वाले रत्नाम निवासना पूरे परिवार शुभकामना। श्रेष्ठ सुरेंद्र जी, राहुल जी, विनीता जी, भव्या जी, युक्ता जी, गीतिका जी, सेठी परिवार इंदौर निवासना पूरे परिवार शुभकामना। श्रेष्ठी नरेंद्र जी, संतोष जी, विकास जी, श्वेता जी, विशाल जी, दिव्या जी, दक्ष जी, परिवेश जी, समस्त परिवार समस्त कटारिया परिवार मेरे के लिए बहुत बहुत मंगलमय शुभकामना। श्रावक श्रेष्ठ श्रीमान doctor Veena ji, doctor SK Patodi, Sanat ji Patodi, Smriti ji, Samar ji, Araisha ji, Abir ji, Shraddha ji, Rohit ji, Abhiyan ji, समस्त पाटोदी टोंगे परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ श्रीमती सुधा जैन, पत्नी राकेश जैन, विवाह वर्षगांठ की मंगलमय शुभकामना। सलील जी, रोबिन जी जैन, विदिशा निवास अरिहंत मंडल अजमेर निवासन पुष्पलता जी, पत्नी प्रदीप जैन, नितेश जैन, अभिष्का जैन, केसरगंज अजमेर निवासन आकांक्षा जैन, पुत्री मनीष जैन अग्रवाल, माई अभियान समस्त परिवार आगरा निवास कमला देवी जी जैन, पत्नी राजेंद्र कुमार जैन, जयपुर निवासना संगीता जी जैन, पत्नी रमाकांत जी जैन, विधि जैन, उमंग जैन, विवाह सानंद संपन्न मंगलमय शुभकामना। निष्ठा प्रियांक, नयोनिका, सात्विक जैन, समस्त परिवार सूरत आगरा निवास समस्त परिवार जयपुर निवासना विमल कुमार जी, अक्षय जी, सुशीला जी, सोनल जी, अंतिमा जी, वैद परिवार कृष्णगढ़ निवासना सुगंधा जी जैन, बाबूलाल जैन, विकास जैन, विद्या जैन, समस्त परिवार मुंबई निवासना उपस्थित समस्त श्री शांति भट्टारक पान प्रसादात सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म स्वशिष्य परस्वर्ग प्रजंतुना। ओम वृषभाद श्री वर्धमान पर्यंता चतुर्विंशति अरंत भगवंता सर्वज्ञा परमंगल नाम दया समस्त शांत्यारा परिवारी मित्रचा सिद्धिं तन्वंतु सद्धर्म कार्य मित्रचा सिद्धिं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमत् पासितंकराय श्रीमद् रत्नतरूपाय दिव्य तेजमूर्तये प्रभामंडल मंडिताय द्वादश गण सहिताय चतुर्थ सहिताय समोसरण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश षट्चत्वारि गुण सहिताय परमेष्टि परम पविताय सम्यज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोक मही व्याप्त अनंत संसार चक्र परिमर्दनानंत ज्ञान दर्शन भी सुखदाय त्रिलोक शंकराय सत्य ज्ञानाय ब्रह्मृत भरत फणामंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोप सर्ग विनाशनाय घाति कर्म शंकराय अजरा अस्माकम श्रावक श्री श्रीमान प्रमोद जी श्रीमती राजेश जी अभिषेक जी अभिलाष जी जैन नागपुर परिवार के लिए मंगलमय परिवार में सुख शांति समृद्धि आरोग्यता की मंगल कामना। श्रेष्ठी माणक चंद जी जैन स्वादनाम धर्मति कमल चंद जी श्रीमती वंदना जी जैन अनुराग जैन प्रियंका जैन हितेश जैन सोनम जैन सोहम जैन बगीचा जैन मनीता जैन समस्त छावड़ा परिवार जयपुर के लिए मंगलमय शुभकामना। ऋषभ जी सुप्रिया जी सुधर जी भाविक जी शोगानी परिवार के लिए मंगलमय शुभकामना। श्रेष्ठी रजनी जैन स्वास्थ्य लाभार्थम समस्त प्रकार की विघ्न निवारण दीपक जी जैन जॉब में सफलता के लिए मंगलमय शुभकामना। वरुण अनंत जैन नोएडा निवास परिवार अक्षत पांडे कैंसर रोग निवारणार्थम शीघ्र स्वास्थ्य अक्षत पांडे के लिए बहुत बहुत मंगल शुभकामना। कानपुर निवासना रामलाल जी कलवाती जी राजेश जी ईसा जी आशी जी रचना जी दिशान जी पार जी सुसनेर वाले रत्नाम निवासना सुरेंद्र जी राहुल जी विनीता जी भव्या जी युक्ता जी गीतिका जी सेठी परिवार इंदौर निवासना नरेंद्र जी संतोष जी विकास जी श्वेता जी विशाल जी दिव्या जी दक्ष जी परवेश जी समस्त कटारिया परिवार अजमेर निवासना श्रावक श्रेष्ठ श्रीमान एस.के. पाटोदी सनत जी पाटोदी डॉक्टर बीना जी पाटोदी स्मृति जी समर जी आयराइशा जी अबीर जी श्रद्धा जी रोहित जी अभियान जी टोंगिया परिवार पाटोदी पर समस्त परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठी श्रीमती जयमाला जी मृदुला जी मुकेश जी अलका जी संदीप जी मनी जी प्रक्षाल जी प्रदीप जी राकेश जी सचांग जी अस्मिता जी समकेश जी प्रियांक जी मानसी जी पवित्र जी समस्त परिवार मेरठ के लिए मंगलमय श्रेष्ठ श्रीमती महेंद्र जी श्रीमती माया जी जैन आनंद जैन तहसीलदार नम्रता जी वीरवर्धन जी मनीष जी चारू जी हितांश जैन मिष्टी जी समस्त परिवार गढ़ा कोटक के लिए बहुत शुभकामनाएं। श्रीमती क्षमा देवी जी जैन रविंद्र जैन मक्कू भैया माया जी राकेश जी लक्ष्मी जी मुकेश जी सपना जी तनेश जी हरसिंह आंशिक जी अतुल जी अकृति जी अल्पित जी नेहा जी लभी जी गरिमा जी अक्षत जी राहुल जी पयोज जी कायांशी जी जैन समस्त सिंघई परिवार मुंगावली के लिए बहुत बहुत मंगलमय शुभकामना। सुधा जैन पत्नी राकेश कुमार जैन विवाह वर्षगांठ की मंगलमय शुभकामना। विदिशना सरिल जी रोविन जी जैन अरिंद मंडल अजमेर निवासन पुष्पप्रसाद जी पत्नी प्रदीप जैन नितेश जैन अविष्का जैन केसरगंज अजमेर निवासना आकांक्षा जैन पुत्री मनीष जैन अग्रवाल माही जी अग्रवाल अभियान अग्रवाल समस्त पर आगरा निवास कमला देवी जी पत्नी राजेंद्र कुमार जैन समस्त परिवार जयपुर निवासना संगीता जी पत्नी रमाकांत जी जैन विधि उमंग के विवाह आनंद संपन्न मंगलवार शुभकामना। निष्ठा जी प्रियांक जी नयनका जी सात्विक जी समस्त परिवार सूरत आगरा जयपुर निवासना विमल कुमार जी अक्षय जी सुशीला जी सोनल जयंतिमा जी वेद परिवार किशनगढ़ सुगंधा जी बाबूलाल जी विकास जैन विद्या जैन समस्त परिवार मुंबई निवासना समस्त तीर्थरक्षक समस्त गौरक्षक समस्त विधानकर्ता समस्त मंदिर निर्माता समस्त गोशाला समस्त धर्मशाला समस्त परिवार के मंगलमय शुभ जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनके लिए शुभकामना, किसी परिवार को रोगी दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य आपकी मंगलमय शुभकामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शानदार समस्त परिवार के लिए बहुत बहुत मंगलमय शुभकामना। व्याधिम घनंतो व्याधिम घनंतो व्याधिम घनंतो श्रीजन विश्वपुदास्माकं सेवकानां सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा सिद्धोष्कर्मशाय दिव्य तेजमूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न प्रनाशनाय सर्वगपंत विनाशनाय सर्पर्क चतुर्भद्र विनाशनाय सर्वरिष्ट शांतिकराय ओम राम ह्रीं ह्रूं रघुराज नमः। मम सर्वविघ्न शांतिं कुरु कुरु मा सतुष्टिं कुरु कुरु मा सपुष्टिं कुरु कुरु स्वाहा। मम कामं प्रतिकामं वलिकामं क्रोधं पापं वैरं च अग्नि वायु भयं सर्वशत्रु विघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराजभयं सर्वचोरदुष्टभयं सर्वसिंहादिभयं सर्वग्रहभयं सर्वदोषव्याधिं डामरं च सर्वपरमन्त्रं सर्वात्मघातं परघातं च सर्वशूलरोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं जररोगं हृदयरोगं मधुरोगं कर्णरोगं पंकजरोगं कैंसर रोगं लंपी रोगं समस्त रोगं च नरमारिं सर्वगजस्सुगो महिष्मारिं सर्वास्यधान विततो गुलपत्र पुष्प फलमारिं सर्वाष्टमारिं सर्वकुरूर वैताल साकनी डाकनी भयानि सर्ववेदनीयं सर्वमोहनीयं सर्वास्तमारिं अस्माकं श्रावक श्रेष्ठ श्रीमान प्रमोद कुमार जी श्रीमती राजेश जी अभिषेक जी अभिलाषा जी समस्त परिवार नागपुर के लिए मंगलमय शुभ परिवार सुख शांति समृद्धि आरोग्यता की मंगलमय शुभकामना। विक्रम जैन बेंगलुरु आरोग्यार्थम शीघ्र स्वास्थ्यार्थम नयन जैन छपार आरोग्यार्थम शीघ्र स्वास्थ्य रजनी जैन स्वास्थ्य हेतु मंगलमय शुभकामना। दीपक जी जॉब में सफलता के लिए मंगलम। वरुण जी अनंत जी नोएडा निवासना पूरे परिवार के लिए मंगल। अक्षत जी पांडे स्वास्थ्यार्थम कैंसर रोग निवारणार्थम कानपुर निवासना। सृष्टि रामलाल जी कमला कलावती जी राजेश जी ईसा जी आशीष जी रचना जी देसान जी पार जी सुरसनेर वाले रत्नाम निवासना सुरेंद्र कुमार जी राहुल जी विनीता जी भव्या जी युक्ता जी गीतिका जी सेठी परिवार इंदौर निवासना नरेंद्र जी संतोष जी विकास जी श्वेता जी विशाल जी दिव्या जी दक्ष जी परिवेश जी समस्त कटारिया परिवार अजमेर निवासना माणिक चंद जी जैन स्वास्थ्य धर्मवृद्धि कमल चंद जी श्रीमती वंदना जी। अनिरुद्ध जी, प्रियंका जी, तेज जी, सोनम जी, सोहम जी, वगीसा जी, मनीता जी, समस्त छावड़ा परिवार जयपुर समय ऋषभ जी, सुप्रिया जी, यशोधर जी, भाविक जी, सौगानी परिवार के लिए मंगल। श्रेष्ठी शिवान, सनत जी पाटोदी, डॉक्टर बीना दी पाटोदी, स्मृति जी, समर जी, आरिशा जी, अबीर जी और श्रद्धा जी, रोहित जी, अभियान जी, समस्त टोंगिया परिवार, पाटोदी परिवार मंगलमय शुभकामना। श्रावक श्रेष्ठ सीमा जयमाला जी, मृदुला जी, मुकेश जी, अलका जी, संदीप जी, मनीष जी, प्रक्षाल जी, प्रदीप जी, राकेश जी, शशांक जी, अस्मिता जी, समकेश जी, प्रियांक जी, मानसी जी, पवित्र जी, समस्त परिवार मेरठ के शुभकामना। मायादेवी जी, महेंद्र जी, आनंद जी, नम्रता जी, वीरवर्धन जी, मनीष जी, चारुल जी, हितांश जी, मिष्टी जी, गड़ाकोटा निवास सब परिवार शुभकामना। श्रीमती क्षमा देवी जी, रमेश जी, मक्कू भैया, माया जी, राकेश जी, लक्ष्मी जी, मुकेश जी, सपना जी, नतनी जी, अंशिक जी, अतुल जी, कृति जी, अर्पित जी, नेहा जी, लभी जी, गरिमा जी, अक्षय जी, राहिल जी, पयोज जी, कायांशी जी, संगई परिवार मुंगावली के लिए मंगलमय शुभकामना। अशुभ कर्जन दुखानि, अशुभ कर्जन दुखानि, अशुभ कर्जन दुखानि, दुष्टन कृतान मंत्र तंत्र दृष्टि मिश्री छल छिद्र दोषान, सर्व दुष्ट देव दाना भी नन्हा संयोग दोषान, सरष्टकुली नागजनि द्विष्भयानि, स्थावर जंगम वृश्चिक सर्पादि कृत दोषान, सरसिंहकृत दोषान, परशत्वाटन विद्वेषन मोहन वशीकरण दोषान, ओम ह्रीं असभ्य श्री दिगंबरजन ज्ञानोदिति छित नारी लस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाण कानन सनत संपादनम चक्रम विक्रम सत्य तेजो बल सौरभि शांति पूर्व पूर्व से जीवानंदन सृजनानंदन सर्व सर्व गोकुलानंदनम सर्व राजानंदनम सर्व ग्राम नगर खेट करपट मट्टा पत्तनम सम्मानंदनम सर्वानंदनम कुरु कुरु स्वाहा। यस् सुखम त्रिशलोकेषु व्याधि वृषम वर्जितम अभ्यम चारोग्य सहस्रस्तु विधेयते। श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यम आरोग्यमस्तु। अस्माकं श्रावक श्री श्रीमान प्रमोद जी, श्रीमती राजेश जी, अभिषेक जी, अभिलाषा जी, नागपुर निवास पूरे परिवार के लिए मंगलमय शुभकामना। समस्त सांध्यार परिवार की मंगलमय शुभकामना। तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन्नानि सदा सन्तु सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनामिद्दंडवृतणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनामिद्दंडवृतणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनामिद्दंडवृतणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनामिद्दंडवृतणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनामिद्दंडवृतणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनामिद्दंडवृतणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनामिद्दंडवृतणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनामिद्दंडवृतणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं अमरस्य अवसनामिद्दंडवृतणं रम सर्व शांतिं कुरु कुरु स्वाहा। आयुर्बल्ली विलासं सकल सुख फलदल्पं धीरं वीरं सर्वचेत्कीर्तिं सिद्धिं वृद्धिं समृद्धि प्रतिदुच्चै प्रतापं कान्तिं शान्तिं समाधि वृतता जगत्मां उत्मां शान्तिधारा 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 सम्पूजिकानां प्रतिपालकनतीन्द्र समान तपोधनानं देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शांति। भगवत जिनेन्द्र करोतु शांति। भगवत जिनेन्द्र करोतु शांति। भगवत जिनेन्द्र शांतिनाथ मुनिश्वतनाथ भगवान की जय।